नमो नमः। भारतीय शिक्षक प्रशिक्षण संस्थान द्वारा शिक्षाशास्त्र छात्राणां कृते आयोजिते अस्मिन् शिक्षार्थप्रकल्पे संस्कृतविषयस्य अभ्यासक्रम पठनार्थं यत् अत्र आयोजनम् अस्ति तस्मिन् उपक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अस्ति। मित्राणि, वयं पूर्णं पाठद्वयं पठितवन्तः। लोकप्रियं संस्कृतं, व्यावहारिकसंस्कृतं च। तृतीयः पाठः अस्ति। तृतीयपाठस्य एषः द्वितीयः भागः। अस्मिन् तृतीयपाठे द्वितीयभागे वयं किं किं पठामः? पश्यन्तु। सर्वप्रथमं पुनः कथायाः एकः भागः, पौराणिककथाः। तत्र द्वे कथे स्तः। एका आरुणिकथा, द्वितीया अष्टावक्रकथा। अनन्तरं वयं पत्रलेखनस्य अभ्यासं करिष्यामः। भवतां मनसि प्रश्नः स्यात्, पत्रलेखनम्? आम्, संस्कृतेन पत्रलेखनं। मित्रं प्रति पत्रं, शिक्षकं प्रति पत्रं केन प्रकारेण लेखनं शक्यते इति अभ्यासं वयम् अत्र करिष्यामः। सर्वप्रथमं कथाभागं पठामः कथां गुरुभक्तस्य आरुणेः। आरुणिः महर्षेः आपोदधौम्यस्य आश्रमे पठति स्म। आश्रमे आरुणिः, उपमन्युः, वेदः च इति त्रयः शिष्याः पठन्ति स्म। आपको यहाँ पर प्रश्न होगा, केवल 3 छात्र? एवं किमर्थम? कारणं महर्षिः आपोदधौम्यः अतीव परिश्रमी आसीत्। अतः सः स्वयं छात्रान् अपि परिश्रमार्थं निरंतरं प्रेरयति स्म। वो निरंतर प्रेरित करते थे और उनसे अत्यधिक परिश्रम भी करवाते थे। इसीलिए जो प्रमादी, जो आलसी होते हैं, वो नहीं टिक पाते। छात्राः, एते त्रयः छात्राः अनन्य गुरुभक्ताः आसन्। ते त्रयः अपि गुरोः आज्ञायाः पालनं तत्परतापूर्वकं कुर्वन्ति स्म। तत्पर होके वो अपने गुरु की आज्ञा का पालन करते थे। कदाचित अपि आज्ञायाः उल्लंघनं न कुर्वन्ति स्म। और केवल 3 छात्र क्यों? तो यहाँ पर उसका उत्तर दिया। कठोर नियमानां कारणतः एव तत्र अधिकाः छात्राः प्रवेशं न स्वीकुर्वन्ति स्म। वहाँ अधिक छात्र प्रवेश नहीं करते थे। क्यों? क्योंकि कठोर नियम रहते थे। और वास्तव में नियम तो कठोर होते हैं, तभी तो हम शिक्षा का स्वीकार अर्थात शिक्षा को प्राप्त कर सकते हैं। उदाहरणार्थम एकः श्लोकः अस्ति, काकचेष्टा बकध्यानं श्वाननिद्रा तथैव च अल्पाहारी गृहत्यागी विद्यार्थी पंचलक्षणम। हम जानते हैं विद्यार्थी के 5 लक्षण यहाँ पर बताए गए। तो वो सभी कठोर नियम में आते हैं कि भाई श्वान निद्रा, कुत्ते जैसी नींद होनी चाहिए, प्रातः ब्रह्म मुहूर्त में उठना वगैरह वगैरह। तो विषयांतरम न कुर्मः। कठोर नियमानां कारणतः तत्र अधिकाः छात्राः न आसन्। एकदा एका घटना घटिता, अतिवृष्टिः। अब यहाँ पर हम देखेंगे तो केवल कथा के कुछ शब्द ही रखे गए हैं और उन्हीं शब्दों के माध्यम से हम पूरी कथा को सुनेंगे, पूरी कथा का निर्माण करेंगे। एकदा वर्षा काले अतिवृष्टिः जाता। बहुत बारिश हुई। गुरुः किं करोति?
शिष्याय आरुणये आदेशं करोति। शिष्य को बुलाया आरुणि को और आदेश किया, आरुणे अस्माकं कृषिक्षेत्रं गच्छ, तत्र कृषिक्षेत्रे जलपूर्तिः भवेत्। बारिश का जो पानी है वो फसल को अच्छी बनाता है, तो बारिश का पानी बह न जाए इसलिए तत्र विद्यमानां कृषिक्षेत्र सीमां अवलोक्य आगच्छतु। क्षेत्रे जलावरोधः आवश्यकः, जल का रुकना, वहां पर ठहरना आवश्यक है, अन्यथा पानी बह गया फसल नहीं होगी। आरुणिः कृषिक्षेत्रं प्रति गच्छति, तत्र सः पूर्णं कृषिक्षेत्रम् अवलोकयति। तदा सः आरुणिः तत्र किं पश्यति? आरुणिः पश्यति कृषिक्षेत्रस्य एकः सीमाभागः खंडितः अस्ति। उस खंडित टुकड़े से, उसी जगह से, तस्मात् स्थानात् संपूर्णं वर्षाजलं कृषिक्षेत्रात् बहिः गच्छति। किं करोमि? आरुणिः स्वयं खननं कृत्वा मृत्तिकाम् आनयति, मृत्तिकां कर्षयति, पुनः एकां लघ्वीं भित्तिं रचयितुं प्रयत्नं करोति। एक छोटी सी दीवार बनाने की कोशिश करते हैं, प्रयत्न करते हैं, किंतु पुनः पुनः जलस्य महान् प्रवाहः इति कारणतः तत्र मृत्तिका न तिष्ठति, मृत्तिका अपि जले प्रवहति। किं करोमि इति आरुणेः मनसि एकः महान् प्रश्नः उद्भूतः। आरुणिः किञ्चित् विचार्य तत्र स्वयमेव निद्रां करोति। निद्रा इत्युक्ते तत्र शयानः भवति, वो वहाँ पर लेट जाता है। बहुकालः गतः तथापि वर्षा न स्थगिता, बारिश रुकने का नाम नहीं लेती। सायंकालः जातः, गुरुः चिन्तितः जातः। आपोदधौम्यः विचारयति, बहुकालः व्यतीतः, किन्तु मम छात्रः कृषिक्षेत्रात् पुनः आश्रमं न आगतः। एवं चिन्तातुरः गुरुः स्वयं अवलोकनार्थं कृषिक्षेत्रं गच्छति। गुरुणा सह तस्य द्वौ छात्रौ अपि गच्छतः। महती वृष्टिः, बहुत बारिश। गुरुः चिन्तातुरः सन् सर्वत्र पश्यति, किन्तु आरुणिः न दृश्यते। अतः गुरुः उच्चैः आरुणे आरुणे इति आह्वानं करोति। अन्ततो गत्वा आरुणिः गुरोः शब्दं शृणोति। तत्रैव शयानः, वहाँ पर लेटे लेटे आरुणिः प्रत्युत्तरं ददाति। गुरो, हे गुरुदेव, अहम् अत्र अस्मिन् कोणे अस्मि। गुरुः तत्र गच्छति, तत्रत्यं दृश्यं पश्यति, अत्यन्तं चकितः, अत्यन्तम् आनन्दितः, प्रसन्नः, भावपूर्णः च भवति। गुरुः साक्षात् तस्य आरुणेः हस्तं गृहीत्वा तं कर्षति, आलिङ्गति च। एवम् अत्र गुरौ स्वयं, गुरोः अवलोकनं, गुरुः स्वयं तथा प्रसन्नः, सः विविधान् आशीर्वादान् प्रयच्छति। आरुणे, विना विद्याभ्यासम् एव निश्चयेन भवान् सर्वशास्त्रपारङ्गतः भविष्यति इति। अग्रे गत्वा सः एव आरुणिः उद्दालकनाम्ना प्रसिद्धः भवति।
समग्र विश्वे तस्य ख्यातिः उद्दालकनाम्ना भवति। मित्राणि, अस्याः कथायाः यदि सारम् अवलोकयामः तर्हि किं भवति? एकं बहु प्रसिद्धं वाक्यम् अस्ति महाकवि कालिदासेन विरचिते रघुवंश महाकाव्ये। आज्ञा गुरूणां ह्यविचारणीया, अर्थात गुरोः आज्ञा अविचारणीया। जब गुरु कोई आदेश करे, गुरुः कञ्चन आदेशं करोति, वयं बहु चिन्तनं न कुर्मः, अनुक्षणं गुरोः आज्ञायाः पालनं करणीयम् इति। मित्राणि, द्वितीयां कथाम् अवलोकयामः। एकम् अत्यन्तं प्रसिद्धं पात्रम् अष्टावक्रः। उपनिषत्सु अपि अष्टावक्रस्य उल्लेखः उपलभ्यते। एषः अष्टावक्रः कः? पश्यामः। उद्दालकस्य शिष्यः कहोडः। उद्दालकः स्वशिष्याय कहोडाय समग्रं वेदज्ञानं दत्तवान्। पूरा का पूरा वेद षडंगों के साथ में उसे पढ़ाया, कहोड को पढ़ाया। ततः तत्पश्चात स्वस्य गुणवत्याः कन्यायाः सुजातायाः पाणिग्रहणम् अर्थात विवाहं तेन सह कारितवान्। केन सह? कहोडेन सह। किसके साथ? कहोड के साथ अपनी पुत्री का विवाह करवाया। किन्होंने? उद्दालक ने। एषः उद्दालकः स्वशिष्याय स्वकन्यां ददाति, विवाहं कारयति। केषाञ्चन दिनानाम् अनन्तरं सा कन्या गर्भवती जाता। एकदा एकः प्रसङ्गः घटितः भवति। कहोडः वेदपाठं कुर्वन् अस्ति। वेदपाठं यदा कुर्वन् आसीत्, जब वो कर रहे थे, तदा गर्भस्थः बालकः उक्तवान्, हे पितः, पिताजी, भवान् अशुद्धं वेदपाठं कुर्वन् अस्ति इति। अब सोचिए, गर्भ में विद्यमान एक छोटा शिशु जिसका अभी जन्म भी नहीं हुआ, वो अपने पिता की क्षति बता रहा है। यहाँ हमें ये भी सोचना होगा, गर्भ में विद्यमान शिशु के ऊपर भी कैसे कैसे संस्कार पड़ते हैं। तस्य शिशोः ग्रहण शक्तिः अत्यंतं विकसिता भवति। जब गर्भस्थ शिशु ने ऐसा कहा, इदं वचनं श्रुत्वा, इस बात को सुनकर के कहोडः सक्रोधम् उक्तवान्, गर्भे तिष्ठन् एव भवान् मम अपमानं कुर्वन् अस्ति इति। अतः अष्टसु स्थानेषु भवदीयं शरीरं वक्रताम् आपनोतु इति शापं ददाति। 8 प्रकार से, मतलब 8 अंगों से तुम वक्र अंग वाले पैदा होगे, ऐसा अभिशाप स्वयं पिता ने दिया। तत्पश्चात तस्य पश्चातापः भवति, किंतु एकवारं निःसृता वाणी पुनः न आयाति। एकवारं मुखात् निःसृतं वाक्बाणं, धनुषः निर्गतं बाणं पुनः न प्रत्यागच्छति। अतः सः गर्भस्थः शिशुः शापग्रस्तः भवति। पुनः अपरः प्रसङ्गः, द्वितीयं प्रसङ्गं पश्यामः। गर्भस्थाय शिशवे एषः कहोडः अभिशापं दत्तवान्। कानिचन दिनानि व्यतीतानि। अनन्तरं कहोडः राज्ञः जनकस्य सभां गच्छति। तत्र किमर्थं गतवान्?
कारणं सः सूचनां प्राप्तवान् यत् जनकसभायां यः कोऽपि जनः शास्त्रार्थं करोति विजयं प्राप्नोति तर्हि बहुविधपुरस्काराणां प्राप्तिः भविष्यति। किन्तु सः कहोडः अनर्थं न जानाति स्म। प्रायः समापन्नविपत्तिकाले धियोऽपि पुंसां मलिनी भवन्ति, ऐसी एक सूक्ति है। आप स्वयं उसका अन्वेषण करके उसका अर्थ देखिएगा। तो पुरस्कारों की अभिलाष के साथ कहोडः जनकसभां गच्छति। तदा तत्र एकः सर्वशास्त्रनिपुणः पण्डितः अस्ति बन्दी, आचार्यबन्दी। आचार्येण बन्दिना सह शास्त्रार्थः करणीयः भवति। तत्र पुनः एकः विचित्रः नियमः। विजयप्राप्तौ बहूनां पुरस्काराणां प्राप्तिः, बहूनां पुरस्काराणां, किन्तु पराजयः यदि भविष्यति तर्हि जलप्रवेशः स्वीकरणीयः भविष्यति, जलसमाधिः, जीवितं मरणं। तथापि कहोडः स्व उपरि विश्वासं धृत्वा शास्त्रार्थे भागं स्वीकरोति। अन्ततो गत्वा सः पराजितः भवति, जलसमाधिं च स्वीकरोति। एतस्याः घटनायाः अनन्तरं कानिचन दिनानि व्यतीतानि। तत्र गर्भस्थः शिशुः जन्म प्राप्नोति। सम्पूर्णं शरीरम् अभिशापकारणतः विकलम् इति कारणात् तस्य नामकरणं भवति अष्टावक्रः। सः आश्रमे बहूनां शास्त्राणाम् अध्ययनं करोति। एवं सः यौवनं प्राप्नोति। एकदा दैववशात्, भाग्यवशात् सः जानाति, उसे पता चल जाता है, आश्रमे विद्यमानः जनः, जिन्हें मैं अपना पिता समझता हूँ, अहं मम पितरं मन्ये, सः मम पिता नास्ति, मम पिता तु कहोडः आसीत्। एकदा आश्रमे अभ्यासं कुर्वन् एषः अष्टावक्रः अवगच्छति, जानाति, कस्माच्चित् शृणोति यत् आश्रमे विद्यमानः मम गुरुः, जिन्हें मैं अपना पिता मानता हूँ, सः मम पिता नास्ति, मम पिता तु अन्यः कोऽपि अस्ति इति। सः मातुः समीपं गच्छति। पुनः पुनः हठाग्रहं कृत्वा एकं प्रश्नं पृच्छति, कः मम पिता, कौन है मेरे पिता। अन्ततो गत्वा बालहठस्य पुरतः माता पराजिता, माता उत्तरति, भवतः पिता कहोडः। घटितं पूर्णं वृत्तान्तं श्रावयति, वो सुनाती है माता अपने पुत्र को। एषः अष्टावक्रः प्रतिशोधयुक्तः जातः। फिर अग्निः दग्धः। सः स्वयं निर्णयं करोति, अहं जनकसभां गमिष्यामि, बन्दिपण्डितस्य पराजयं कारयिष्यामि, शास्त्रार्थे विजयं प्राप्स्यामि, प्रतिशोधं स्वीकरिष्यामि। आश्रमे विद्यमानाः सर्वे जनाः निवारयन्ति, नैव, न गच्छतु, पुनः किमपि कष्टम् आपतिष्यति। किन्तु अष्टावक्रः न शृणोति। सः मित्रेण सह जनकसभां गच्छति। जनकसभायाः प्रवेशद्वारे एव अष्टावक्रस्य विकलं वक्रं शरीरं दृष्ट्वा सर्वे सभासदाः हसन्ति, उपहासं कुर्वन्ति। किन्तु अष्टावक्रः किमपि न वदति। सः राजसभां प्रविशति, आह्वानं करोति बन्दिपण्डितेन सह शास्त्रार्थं कर्तुं। तस्मिन् समये अपि बहवः जनाः हास्यं कुर्वन्ति, उपहासं कुर्वन्ति। तदा अष्टावक्रः अपि अट्टहास्यं करोति।
बुद्धिमान जनकराजा सविनयं पृच्छति, हे बाल, एतेषां सर्वेषां हास्य प्रयोजनं तु अहं जानामि, किन्तु भवान् किमर्थम् अट्टहास्यं करोति? कृपया कारणं वदतु। तदा अष्टावक्रः प्रत्युत्तरं ददाति, हे राजन, अहम नावगच्छामि, मैं समझ नहीं पा रहा हूँ। एते सर्वे कस्य उपरि हास्यं कुर्वन्ति? घटस्य उपरि घटं दृष्ट्वा हसन्ति अथवा घटनिर्मातुः उपरि हास्यं कुर्वन्ति? इस घड़े को, इस मनुष्य को बनाने वाले के ऊपर हास्य कर रहे हैं या इस मनुष्य के ऊपर हंस रहे हैं? इति गभीरं प्रश्नं पृच्छति। पूर्णा सभा स्तब्धा भवति। अष्टावक्रः हठेन बन्दिना सह शास्त्रार्थं करोति। शास्त्रार्थे अष्टावक्रः विजयं प्राप्नोति, किन्तु अन्ते विजयदक्षिणारूपेण अष्टावक्रः जनकसभायां प्रार्थयति, एषा कुप्रथा, एषः दुष्टः नियमः अत्रैव स्थगितः भवतु। शास्त्रार्थः वादविवादार्थं नास्ति, शास्त्रं ज्ञानार्थम् अस्ति। शास्त्रं कस्यचित् निर्दोषस्य, कस्यचित् मनुष्यस्य प्राणस्वीकरणार्थं नास्ति, शास्त्रं तु जीवनविकासार्थम् अस्ति। अतः एषा कुप्रथा स्थगिता भवतु। इस कुप्रथा को बंद कीजिए। और ये बंदी जी को भी यहाँ पर किसी भी प्रकार की कोई सज़ा नहीं होनी चाहिए। यही उनके लिए शिक्षा होगी। बंदी पंडितस्य अपि गर्वभंगः भवति। एकः सामान्यः 16-17 वर्षीयः युवकः, बालः इव, सः एवं एकम् उत्तमम् उपदेशम्, उत्तमम् आदर्शं समाजे उपस्थापयति। मित्राणि, स्मृतिग्रन्थेषु अपि एकं सुन्दरं वचनम् अस्ति। ऋषयः चक्रिरे धर्मं योऽनुचानः स नो महान्। सः जनः, नो अर्थात नः, षष्ठी विभक्ति बहुवचनम, वही व्यक्ति हमारे लिए महान है जो ज्ञानी है। यह ज्ञानी अस्ति। इसकी पूर्व पंक्ति अगर देखें, न हायनैः न पलितैः न वित्तेन न बंधुभिः ऋषयः चक्रिरे धर्मं योऽनुचानः नो महान। पके हुए बाल से, बड़ी उम्र से कोई व्यक्ति बहुत धन संपत्ति की प्राप्ति करने से कभी महान नहीं होता, अपितु यह ज्ञानी अस्ति, सः महान अस्ति। तस्य ज्ञानिनः अष्टावक्रस्य जय जय घोषः भवति जनकसभायाम्। एषा कथा अत्र सम्पन्ना भवति। मित्राणि, अग्रिमम् अंशं वयं पठामः पत्रलेखनं। पत्रलेखनं किमर्थम् इति प्रश्नः भवति। जीवने पत्राणां महत्त्वं किं, कः न जानाति। साम्प्रतसमये तकनीकी, आधुनिकतकनीकी यदा अत्यन्तं विकसिता अस्ति, तदा विविधानि पत्राणि सन्ति, विविधमाध्यमाः सन्ति। यथा ईमेल् माध्यमेन, वाट्सप् माध्यमेन, फेस्बुक्, ट्विटर्, इन्स्टाग्राम् माध्यमेन वयं पत्राणि प्रेषयामः। अस्तु, कदाचित् पत्रलेखनं न भवति, किन्तु तेन रूपेण, इन जो माध्यमों के माध्यम से भी यदि हम संस्कृतेन पत्रलेखनं कुर्मः, तस्य कश्चन विशेषः आनन्दः अस्ति। अत्र कानिचन कारणानि प्रदत्तानि सन्ति पत्रलेखनं किमर्थमिति। प्रतिदिनं वयं पत्रस्य आवश्यकताम् अनुभवामः। पारिवारिकवृत्तस्य आदानप्रदानाय, निमन्त्रणदानाय, शुभप्रसङ्गेषु निमन्त्रणं दातुं, विविधेषु अवसरेषु शुभकामनादिसन्देशानां प्रेषणाय च प्रायेण वयं सर्वे
पत्रव्यवहारं कुर्मः। न केवलम् एतदेव, अपि तु विविधेषु व्यवसायेषु कार्यालयेषु च विविधानि प्रयोजनानि उद्दिश्य, भिन्न भिन्न प्रयोजन को लेकर के वयं सर्वे विविध प्रकारकाणि पत्राणि लिखामः। हम लिखते हैं। एवं प्रकारेण पत्रस्य द्विविधं स्वरूपं भवति। व्यक्तिगतम् अथवा वैयक्तिकं, व्यावसायिकं च अथवा कार्यालयीयं च इति। पत्रे मुख्यभूताः बिन्दवः के के सन्ति? कान् अंशान् स्वीकृत्य वयं पत्रलेखनं कुर्मः इति प्रश्नः यदा भवति तदा उत्तररूपेण पश्यामः। तत्र एतानि आवश्यकानि। एतानि अर्थात् माङ्गलिकं पदं श्री गणेशाय नमः, श्री कृष्णार्पणमस्तु, भारत माता की जय, श्री गणेशाय नमः, कृष्णं वन्दे जगद्गुरुं, न केवलं तावदेव तस्मै श्री गुरवे नमः, किमपि लिखामः। माङ्गलिकं पदं। स्थानं, यत्र उपविश्य पत्रं लिखामः तस्य स्थानं, दिनाङ्कः च। संबोधनं, मित्रं प्रति पत्रं लिखामः, भिन्नं संबोधनं। गुरुं प्रति लिखामः, भिन्नं संबोधनं। पुत्रं प्रति लिखति, भिन्नं। छात्रं प्रति भिन्नं। आत्मीय छात्र, परमस्नेही मित्र, आदरणीय गुरु, माननीय व्यवस्थापक महोदय, एवं संबोधनं भवति। अनन्तरं शिष्टाचारः, नमस्कारः, नमस्ते इत्यादीनि। कुशलसूचनाम् अपि लिखामः। पहले हम सभी जानते हैं क्या करते थे लिखने वाले? अत्र कुशलम तत्र अस्तु। अत्र कुशलम, यहाँ सब ठीक है। तत्र अस्तु, वहाँ पर भी ठीक हो, ऐसी कामना करते हैं। इति शिष्टाचार कुशलसूचना। अनन्तरं पत्रस्य मुख्यः विषयः अर्थात् संदेशः। अन्ते उपसंहारः। उपसंहारः, जैसे मैं अपने मित्र को लिख रहा हूँ, आगे हम देखेंगे मित्र के साथ कैसे पत्र व्यवहार किया जाता है। तो उपसंहार में आपको यहाँ पर सभी लोग आपका स्मरण कर रहे हैं, यथा शीघ्र पधारना इत्यादि यत्किमपि। अभिवादनम, यदि छोटा है कोई व्यक्ति उम्र में, वय में, यदि सः जनः लघुः अस्ति, वयं किं लिखामः? आशीर्वचनम्। यदि ज्येष्ठः अस्ति, अभिवादनम्। अन्ते प्रेषकस्य परिचयः अथवा हस्ताक्षरम्, अथवा द्वयमपि, प्रेषकस्य परिचयः हस्ताक्षरं च। मित्राणि, हमने अभ्यासक्रम में देखा 2 प्रकार के पत्रों का वहाँ पर उल्लेख किया गया है, किंतु केवल 2 प्रकार ही नहीं, पत्रों के अनगिनत प्रकार हो सकते हैं। अत्र सर्वप्रथमं मित्रं प्रति एकं पत्रं लिखितम् अस्ति। पश्यामः। तस्मै श्री गुरवे नमः। गान्धीनगरतः एकः अस्ति धवलः। सः पत्रं लिखति स्वमित्राय चिरागाय। प्रियमित्र चिराग, अहम् अत्र कुशली। भवतः पत्रं दृष्ट्वा मम महान संतोषः जातः। आपका पत्र मिला, मुझे बहुत संतुष्टि हुई। भवान वक्तृत्व स्पर्धायां सुवर्ण पदकं प्राप्तवान इति ज्ञात्वा महान संतोषः जातः। खूब संतुष्ट हुआ मैं कि तुम्हें स्वर्ण पदक मिला। सफलतायै अभिनंदनम्। भवान सम्यक् परिश्रमं करोति, फलम् अपि प्राप्नोति, अतः मम बहु आनंदः अभवत्। अब धवल का मित्र जैसा तैसा तो है ही नहीं, बहुत कठोर परिश्रम करता है,
तो फल की प्राप्ति भी होती है, ऐसा धवल कह रहे हैं यहाँ पर। गृहे सर्वे कथम संति, घर पे सब लोग कैसे हैं, कुशल मंगल। मम जननी भवंतम बहुस्मरति, विराम काले भवंतम आगंतुम सूचितवती अस्ति, यहाँ पर आने के लिए आपको निमंत्रण दिया है, आओ। विराम काले, अभी कदाचित व्यस्तता हो तो विश्राम काले, विराम दिनेषु दीपावली, ग्रीष्म विराम, जन्माष्टमी इत्यादि अवकाश दिनेषु आगच्छतु इति मम माता सूचितवती अस्ति। अन्यत् सर्वं कुशलम्, प्रत्युत्तरपत्रं लिखतु, भवदीयः स्नेही धवलः। मित्राणि, एतदेकं सामान्यं पत्रम् अस्ति। वयम् अत्र विविधान् सन्देशान् लेखितुं शक्नुमः। अतः स्वबुद्ध्या स्वविवेकेन सामान्यवाक्यैः वयं पत्रलेखनस्य अभ्यासं कुर्मः। अहं स्वयमपि सगौरवं वदामि, प्रायः, मैं ऐसा नहीं कहता हूँ 100%, किंतु प्रायः अहं संस्कृतेन पत्रलेखनं, अणुसन्देशलेखनं, ईमेल् लेखनम् अथवा अन्योन्यमाध्यमेषु संस्कृतद्वारा प्रत्युत्तरं दातुं प्रयत्नं करोमि। तस्य आनन्दः अलौकिकः अपारश्च अस्ति। अन्ते एकं पत्रम् अहम् अत्र लिखन् अस्मि मम शिक्षकं प्रति। मम शिक्षकः अर्थात् यस्य समीपे अहं माध्यमिकविद्यालये पठितवान्, अहं तस्मै एकं पत्रं लिखामि। आगच्छन्तु पश्यामः। मित्राणि, मम शिक्षकं प्रति अहं पत्रं लिखामि, भवन्तः अवलोकनं कुर्वन्तु। आरम्भे माङ्गलिकं पदं श्री गुरवे नमः इति एतत् एकं माङ्गलिकं पदं। तत्र समीपे एव स्थानं, गान्धीनगरम्। इदानीं तत्रैव पुनः दिनाङ्कलेखनं करोमि। अद्य दिनाङ्कः अस्ति 9 फेब्रुवरी मासः 2022 वर्षम्। पुनः संबोधनं करोमि। संबोधने परम आदरणीय, संधिं करोमि चेत् परमादरणीय, परमादरणीय। मम शिक्षकस्य नाम अस्ति सतीशः। अहं लिखामि सतीश महोदय। अस्तु, एतत् सम्बोधनं सम्पन्नं। शिष्टाचारः पालनीयः, अतः शिष्टाचाररूपेण अहं लिखामि सादरं प्रणमामि। एषः अस्ति शिष्टाचारः। अनन्तरं कुशलसूचनां ददामि। गुरो, अहम् अत्र कुशली अस्मि। भवतः, आपनी, आपकी कुशलतां प्रार्थयामि।
प्रार्थयामि। एषा अस्ति कुशलसूचना। मुख्यः सन्देशः। मुख्यसन्देशे अहं लिखामि विशेषतः निवेदयामि यत् आगामिनि सप्ताहे मम गृहे वास्तुपूजनम् अस्ति। शुभ प्रसंगे भवतः आशीर्वचनम् आवश्यकम्। पुनः गृहजनाः सर्वे बहु स्मरन्ति। अन्ते अभिवादनं पुनः पुनः प्रणामाः। एवम् अहं स्वयं प्रेषकरूपेण मम हस्ताक्षरं करोमि। भवदीयः कृपापात्रः गोपालः। एवं वयं कञ्चन विषयं स्वीकृत्य अस्माकं गुरवे, शिक्षकाय अथवा आदरणीयजनाय अथवा प्रीतिपात्रजनाय, सख्यै, सखानिमित्तं सर्वेभ्यः संस्कृतेन विविधानि पत्राणि लेखितुं शक्नुमः। तत्र उत्सवविशेषशुभकामनाः अपि भवितुम् अर्हन्ति। प्रियच्छात्राः, अत्र केवलम् उदाहरणस्वरूपं पत्रद्वयं प्रदत्तम् अस्ति। मित्रं प्रति अथवा शिक्षकं प्रति। एतदेव पत्रं किंचित दीर्घं भवितुम् अर्हति। जैसे मैंने यहाँ पर लिखा अपने शिक्षक को कि भाई आपके आशीर्वचन की अपेक्षा है, कृपया उपस्थितः भवतु, कृपया अवश्यम् आगच्छतु। यदि उत्सवदिनविशेषाः सन्ति, दीपोत्सवस्य शुभकामनाः, नूतनं वर्षं मङ्गलं भवतु,
जन्मदिनशुभकामनाः, जन्मदिनमङ्गलकामनाः, विवाहदिनस्य सहृदयं शुभकामनाः। एवम् असङ्ख्यानि उदाहरणवाक्यानि वयं स्वयं रचयित्वा अथवा कुतश्चित् प्राप्य लेखितुं शक्नुमः। वयम् आशां कुर्मः यत् तृतीयपाठस्य एषः द्वितीयः भागः भवतां कृते कुत्रचित् साहाय्यं करिष्यति इत्येव। धन्यवादः। पुनर्मिलामः। नमो नमः।